ॐ अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रमोदिनीं श्रियं देवीमुपहरे श्रीमा देवी जुषतां कामसोऽस्मितां हिरण्यप्रकारामार्दां ज्वलन्तीं तृप्तां जन्तं तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां योपहवे श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नस्पृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु या मायान्तरायाश्च लक्ष्मी उपैतु मां देवशकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं ऋद्धिं ददातु मे। स्तुतिपिशासमलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां सर्वां निर्गुणमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणम् ईश्वरीं सर्वभूतानां तां योपहनवे श्रियं मनसः काममाकोतिं वाचः सत्यमीशहि पशूनां रूपमन्यस्य मयि सृष्यतां यशः कर्दमेन प्रजाभूता मयि शम्भः श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः श्रियन्तु सिद्धानि चिक्लीतवशमे गृहे नित्यदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्राय करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतिं गावो दास्योऽश्वान् वीर्यं पुरुषानहं यः शुचिः प्रयतो भूत्वा दास्योमन्वहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत्। पद्मानने पद्मपत्रे पद्मवित्रे पद्मकलातयाक्षि विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि त्वं निधत्स्व। पद्मानने पद्म उरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम्। अश्वदायि गोदायि धनदायि महाधने धनं मे जुषतां देवी सर्वकामांसु देहि मे। पुत्रपौत्रधनं धान्यं हस्तस्वान्तरीधर्मं प्रधानां भवति माता आयुष्मन्तं करोतु मे। धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेय सोमं पिब सोमं पिबतु विग्रहा सोमं धनस्य सोमिनो मह्यं ददातु पोषिणा। न क्रोधो न मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तास्तेषु कृपापिनां सरसीनलये सरोजहस्ते धवलतरां सुसुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं विष्णुपत्नी क्षमां देवी माधवीं माधवं प्रियां लक्ष्मीं प्रियसखीं भूमिं नमामि च्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। आनन्दः करदमः श्रीदश्चिक्लीत इति विश्रुता ऋषयः श्रियः पुत्राश्च श्रीदेवीर्देवता मता ऋणरोगादिदारिद्र्य पापक्षुदममृत्यवः भयशोकमनस्तापा नश्यन्तु मम सर्वदा। श्रीवर्चस्वम् आयुष्यम् आरोग्यं विधानोच्छभमानं महीयते। धनं धान्यं पशुपुत्रं बहु संवत्सरं दीर्घमायुः।